हरि ओं बुधकवचम् अस्य श्रीबुधकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप्छन्दः बुधो देवता बुधप्रीत्यर्थं जपे विनियोगः अदबुधकवचं बुधस्तु पुस्तकधरः कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तदा नेत्रे ज्ञानमयं पातु स्तोत्रे पातु निशाप्रियः गृणुं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विधो पुत्रो भुजो पुस्तकभूषणः वक्षः पातु वराङ्गस्य हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनीरोहिणेयश्च पातु जङ्गे उकिलप्रदः पादो मे बोधनः पातु पातु सौम्यौः उकिलं वपुः एतद्धि दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखविनाशनम् आयुरारोग्यशुभदं पुत्रपौत्राप्रवर्धनं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् इति श्री ब्रह्मवैवर्तपुराणे बुधकवचं सम्पूर्णम्।